यज्ञोपवीतधारणमन्त्रः। ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापो ज्योतिर्सोमृतं ब्रह्म भोर्भुवस्सुवराप। ओं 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 अमोवास्य समस्त दुर्दक्षद्वारां श्रीपरमेश्वरं प्रीत्यर्थं सौरस्मार्तां विहितां सदाचारां नित्यकर्म अनुष्ठानां योग्यता सिद्ध्यर्थं ब्रह्मतेजो अभिवृद्ध्यर्थं यज्ञोपवीत धारणं करिष्ये। यज्ञोपवीत महामन्त्रस्य परब्रह्म ऋषिः तुष्टुप्छन्दः परमात्मा देवता। यज्ञोपवीत धारणे विनियोगः। यज्ञोपवीतं परमं पवित्रं प्रजापते यः सहजं पुरस्तात्। आयुष्यम् अग्रियं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं परमं पवित्रं प्रजापते यः सहजं पुरस्तात्। आयुष्यमग्रियं प्रतिमञ्चमुग्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं परमं पवित्रं प्रजापते यः सहजं पुरस्तात्। आयुष्यमग्रियं प्रतिमञ्चं शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। इति यज्ञोपवीतं धृत्वा आचम्याम् उपवीतं भिन्नतन्धं जीर्णं कश्मलदूषितं विसृजामि पुनर्ब्रह्म वर्चो दीर्घायुरस्तु मे। इति जीर्णं यज्ञोपवीतं जले विसृज्य आचामेते। ओं तत्सब्रह्मार्पणमस्तु। हरिः ओं हरिः ओं हरिः ओं।